गणपतिगुं हवामहे प्रियाणान्त्वा प्रियपतिगुं हवामहे निधीनान्त्वा निधिपतिगुं हवामहे वशो ममः आहमजानि करोतमजासि गर्भतमः सुमुखस्य गदन्तश्च कपिलो गजकर्णकः लम्बोदरस्य विक्रमविघ्ननाशो विनायकः धूम्रकेतुर्गणाध्यक्षो बालचन्द्रो गजाननं द्वादशेतानि नामानि यः पठेत् शृणुयादपि विद्यारम्भाहे च प्रवेशे निर्गमे तदा संग्रामे संकटे विघ्नस्तस्य न जायते शुक्लाम्बरं धरं देव शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत सर्वविघ्नप्रशान्तयतः यावत् तत्र स्थिरभवः दीपपूजनं समर्पयामि। दीपरूपी देवता अग्निदेवताને પ્રાર્થના કરી કહેવાનું કે પ્રભુ અમે અમારા દુકાનની અંદર શ્રદ્ધાપૂર્વક ભગવાન સત્યનારાયણની ગણપતિ દાદાની પૂજા કરીએ છીએ। આ પૂજનમાં તમારું સાક્ષી પૂરજો અને જ્યાં સુધી આ કથા પૂર્ણ ન થાય ત્યાં સુધી તમારી જ્યોતને પ્રજ્વલિત રાખજો। દીપસ્થ દેવતા પૂજનાર્થે પુષ્પમક્ષદાન સમર્પયામિ। બોલો અક્ષદાન સમર્પયામિ। બોલો સૂર્યનારાયણ દેવ કી જય। ભગવાન ભોળાનાથને યાદ કરી જાઓ। हरि ओम ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमेव वन्दना मृत्युर्मुक्षीयमामृतातः। सौराष्ट्रे सोमनाथं च श्रीशैली मल्लिकार्जुनम् उज्जैन्यं महाकालम् ओंकारं ममलेश्वरं वरण्यां वैद्यनाथं च डाकिन्या भीमशंकरं सेतुबन्धु रामेशं नागेशं दारुकावने वारण्यास्यातु विश्वेश्वं त्रयंबकं गौतमी तटे हिमालये तु केदारं गृष्णुस्व शिवालयम् एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठे नरं सप्तजनं कृतं पापं स्मरेत् विश्वयन्तिः इति महादेवी नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधि कुर्मः स्नानार्थं। देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु विद्यारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमस्तस्यै। पुष्पं समर्पयामि। नमस्काराणि समर्पयामि। उरुपद शिवशिवपद्यां पुंसुजयतः मंगलम भगवान विष्णु बंधु बलिराजा दानविंद्रो महबल तेन वदनामि रक्षे रक्षमाचलमाचलः।